नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ 30तमोऽध्यायः। विदुर उवाच ये त्वया विहिता ब्रह्मन् सुता पराचीन बर्हिषः ते रुद्रगीतेन हरिं सिद्धिमापु प्रतोष्यकां किं बार्हस्वप्तेह परत्रवाद कैवल्यनाद प्रिय पार्श्ववर्तिनः आसाद्य देवं गिरिशं यदृच्छया प्राबुपरं न्यूनमदप्रचेतसः मैत्रेय उवाच प्रचेतसौन्दर्युदौ पितुरादेशकारिणः जवयज्ञेन तपसा पुरञ्जनमतोषयन् दशवर्षसहस्रान्ते पुरुषस्तु सनातनः तेषामाविरभूत्कृच्छं शान्तेन शमयन् ऋचा सुपर्णस्कन्दमारूढो मेरुशृङ्गमिवाम्बुदः पीतवासा मणिग्रीवः कुर्वन् विधिर्मैराल्दिशः काशिशुष्णा कनकवर्णभूषणेन भ्राजत्कपोलवदनो विलसत्किरीटः अष्टायुधैनुच्चरै मुनिभिः सुरेन्द्रैः राविसेतो गरुडः किन्नरगीतकीर्तिः पिनायदाब्दष्टभुजमण्डलमध्यलक्ष्म्यां स्पर्धश्रिया परिवृतो वनमालयाद्यः बहिष्मदः पुरुष आहत् सुतान् प्रपन्नान् पर्जन्यनादरुदया सकृदानवलोकः। श्रीभगवानुवाच वरं वृणीध्वं भद्रं वो यूयं मे नृपनन्दनाः सौहार्देन पृथक् धर्म तुष्टोऽहं सौहृदेन वा योऽनुस्मरति सन्ध्यायां युष्माननुदिनं नरः तस्य भादृश्वात्मसाम्यं ततो भूतेषु सौहृदं ये तु मां रुद्रगीतेन सायं प्रातः समाहिताः सुवन्द्यकं कामवरान् दास्ये प्रज्ञां च शोभनां यद्यूहं पितुरादेशम् अग्रहीष्टं मुदान्विताः अदो व उशती कीर्तिर्लोकाननुभविष्यति बविधा विश्रुतपुत्रो नवमो ब्रह्मणो गुणैः य एदामात्मवीर्येण त्रिलोकीं पूरयिष्यति कन्दो प्रमोचया लब्धा कन्या कमललोचना तां चापविधां जगृर्बुर्बहुरो नृपनन्दनाः क्षुत्क्षामाया मुखे राजा सोमपीयूषवर्षिणीं देशिनीं रोदमानाय निदधे सयदान्वितः प्रजाविसर्ग आदिष्टा पित्रा मामनुवर्ततां तत्र कन्यां वरारोगां तामुद्वहतमाचिरम् अपृथर्धर्मशीलानां सर्वेषां वसु मध्यमा अपृथग्धर्मशीलेयं भूयात् पत्न्यपिताशयां दिव्यवर्षसहस्राणां सहस्रहदमौजसः भौमान् भोक्ष्य भोगान् वै दिव्यांशानुग्रहान् मम अदमय्यनपायिन्या भक्त्या पक्वगुणाशयः उभयास्यदमद्धाम निर्विद्यन्निरया ददः गृहेष्वाविशदां चापि पुंसां कुशलकर्मणां मध्वार्ताया दयामाना न बन्धाय गृहामताः न व्यवदृद्धये यज्ञो ब्रह्मैतद्ब्रह्मवादिभिः न मुह्यन्ति न शोचन्ति न हृष्यन्ति यदो गदाः मैत्रेय उवाच एवं ब्रुवाणं पुरुषार्थभोजनं जनार्दनं प्राञ्जलय प्रेचतसः तदर्शनद्वद्दस्तमोरजोमला गृणा गृणन् गद्गदया सुहृत्तमं प्रचेतस ऊचुः नमो नम क्लेशविनाशाय निरूपितोदारगुणाह्वयाय मनोवजो वेगपुरोजवाय सर्वाक्षमार्गैरगदाध्वने नमः शुद्धाय शान्ताय नमस्वनिष्ठया मनस्य पार्थं विलसद्वयाय नमो जगत्स्थानलयोदयेषु गृहीतमाया गुणविग्रहाय नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वदां नम कमलनाभाय नम कमलमालिने नम कमलपादाय नमस्ते कमललक्षणां नमः कमलकिञ्जकल्प पिशङ्गामलवाससे सर्वभूतनिवासाय नमो युङ्क्ष्महि साक्षिणे रूपं भगवदा त्वेद दशेशक्लेशसंशयम् आविष्कृतं न क्लिष्टानं किममन्यद्ददुकम्बिदम् एतावदं हि विद्भुभिर्भाव्यं दिनेषु वत्सलैः यदनुस्मरते काले स्वबुद्ध्या भद्ररन्दना येनोपशान्तिर्भूतानां क्षुल्लकानामपि हताम् अन्तर्हितोऽन्तर्हृदये कस्मानो वेदनाशिषः असावेव वरोश्रागम् सीदं जगदपदे प्रसन्नो भगवान् येषामम् अपवर्गगुरुगतिः वरं वृणीमहेथापि नादत्वत्परदपरात् न ह्यन्दस्त्वद्विभूतीनां सोनन्द इति गीयसे पारिजातेञ्जसा लब्धे सारङ्गोऽन्यन्न सेवते त्वद्विङ्क्रिमूलमासाद्य साक्षात् किं किं वृणीमहि यावत्ते मायया स्पृष्टा ब्रह्म इह
कर्मभिः तावद्भवत् प्रसङ्गानां सङ्गस्यानो भवे भवे तुलया मल्लवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुदाशिषः यत्रेण्यनेकदा मृष्टां तृष्णया प्रशमो यतः निर्वैरं यत्र भूतेषु नो द्वेगो यत्र कश्चन यत्र नारायणः साक्षात् भगवान्यासिनां गतिः संस्तूयते तत्कथासु मुक्तसङ्गै पुनः पुनः तेषां विचरतां पद्भ्यां तीर्थानां पावने च या भेदस्य किन्न रोचेद तावकानां समागमः वयं तु साक्षात् भगवन् भवस्य प्रियस्य सख्यो क्षणसङ्गमेन सुदीक्षि किञ्च्यस्य भवस्य मृत्यो भिक्षत्मदं ताद्य गतिं गदा स्मः यन्न स्वदीदं गुरवः प्रसादितो विप्राश्च विद्यार्च सदानुवृत्त्या आर्यानदा सुहृदो भ्रातरश्च सर्वाणि भूतान्यनसूयैव यन्न सुदप्तं तव एतदीश निरन्दसां कालमदभ्रमस्तु सर्वं तदेतत् पुरुषस्य भूम्नो वृणिमखेते परितोषणाय मनुस्वयं भूर्भगवान् भवश्च येन्यो तव ज्ञानविशुद्धसत्त्वाक अदृष्टभारा अभियन्मिहिन्मिक सुबन्धवन्द्यो त्वा समं गृणीमः नमः समाय शुद्धाय पुरुषाय पराय च वासुदेवाय सत्त्वाय तुभ्यं भगवते नमः मैत्रेय उवाच इति प्रचेतोभिरभिष्टुतो हरिः प्रीतस्तदेत्याकक्षरण्यवत्सलः अनिच्छतां यानमदृप्तचक्षुषां ययौ स्वादामानपवर्गवीर्यकाम् अदनिर्याय सलिलात् प्रचेतस उदन्वतः वीक्षा कुप्यन्द्रुमै छन्ना गागां रोदमिवोच्छ्रितैः तदोऽग्निमारुतौ जराजन् ममुञ्जं मुकुतोरुषा महीं निर्विरुद्धं कर्तुं संवर्तक इवात्यये भस्मसात्कृत्यमाणान्दा तामुद्रान् वीक्ष्य पितामहः आगतः शमयामास पुत्रान् बहिष्मदोनयैः तत्रावशिष्ट ये वृक्षा भीदा दुहितरं तदा उज्जहृस्ते प्रजेतोभ्य उपदिष्टा स्वयं बभूव ते च ब्रह्मण आदेशान् मारिष्यामुपयेमिरे यस्यामहदवज्ञानात् अदज्यन्यजनयो निजक चाक्षुषे त्वन्दरे प्राप्ते प्राक्सर्गे कालविद्रुते यः ससर्ज प्रजा इष्टाः सदक्षो दैवदचोविदः यो जायमानः सर्वेषां तेजस्तेजस्विनां मृजा स्वयोपादत्तदाक्ष्या च कर्मणां दक्षमब्रुवान् तं प्राजा सर्गरक्षायाम् अनादिरभिक्षिच्य च युयोज युयुजेन्यां च सवै सर्वप्रजोपदीन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे त्रिंशत्तमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।